श्री गणेशाय नमः श्री गुरुदेव श्रीगुरुदेवदत्तात्रेयाय नमः अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अद्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अद्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय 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 प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तातयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तातयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तातयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय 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 प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय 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 प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय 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 प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापः प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेजो दत्तात्रयो महामुनि तस्य स्मरणमात्रेण सर्वपापय प्रमुच्यते अत्रिपुत्रो महातेज